ॐ श्रीमहादेवे नमः श्री दुर्गा अष्टोत्तरशतनामस्तोत्र ईश्वर उवाच शतनाम प्रवक्ष्यामि शृणुष्व कमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता सदा भवेत् ॐ सती साध्वी भवप्रीता भवानी भवमोजिनी आर्या दुर्गा जया जात्या त्रिनेत्राशूलधारिणी पिनागधारिणी चित्रा चण्डखण्डा मनोबुद्धिरहङ्कारा चित्तरूपा चिदाचिदिः सर्वमन्त्रमयी सत्या सत्यानन्दस्वरूपिणी अनन्दा भाव्या भवा भव्या सदा गतिः शाम्भवी देवमाता चिन्तारत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाडलापाडलावती पट्टाम्बरपरीधान कलमञ्जीरञ्जिनी अमेय विक्रमा सुन्दरी कुलसुन्दरी वनदुर्गा च मातङ्गी मदङ्गमुनिपूजिता ब्राह्मी माहेश्वरी चैन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मी च पुरुषागृदी विमला उत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुल बहुलप्रेमा सर्ववाहनवाहना निशुम्भशुम्भहननी महिषासुरमर्दिनी मधुकैठबह्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानवखादिनी सर्वशास्त्रमयी सत्या वास्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकास्त्रस्य धारिणी कुमारी चैककन्या च कैशोरी युवतीयतीः अप्रौढौ चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रि कालरात्रितपस्विनी नारायणी भद्रकाली, विष्णुमाया जलोदरी शिवदूदी च अनन्दा परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी ऐदं नित्यं दुर्गा नाम शदाष्टकं नासाध्यं विद्यते देवी त्रिषु लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्दे लभेन्मुक्तिं च चा शाश्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवी सुरेश्वरीं परया भक्त्या पठेन्नाम शदाष्टगं तस्य सिद्धिर्भवेद्देवी सर्वैसुरवरैरपि राजानो दासदां गान्धी राज्यश्रियमवाप्नुयात् गोरोचना रक्तकुङ्कुमेन सिन्धूरकर्पूरमधुत्रयेण विलिख्ययन्द्रं विधिना विधिज्ञो भवेत् सदा धारयदे पुरारिः निशामग्रे चन्द्रे शतविशां गदे विलिख्य प्रपटेत् स्तोत्रं स भवेत् संवदा इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं समाप्तम् ॐ श्रीमहादेवे नमः